अत्र कथायाः नायिका अस्ति भाग्यश्री नाम कन्या या प्रतिभाशालिनी विद्यार्थिनी, किन्तु तस्याः एकः महद्दोषः अस्ति कार्यविलम्बः। सा सदा उत्तमानि सङ्कल्पानि करोति, किन्तु तस्याः करणीयपटलम् अनवरतं वर्धते, समयसीमा च समीपं गच्छति। अद्य पश्यामः यथा तस्याः कार्यविलम्बः तस्याः मित्राणि च प्रभावितानि भवन्ति। भाग्यश्री भवता तया सह कर्मिणाम् आसीत्। जानामि जानामि श्रुति करिष्यामि। केवलं युक्तं लेखनी आनयामि, तदनन्तरं किञ्चित् खाद्यम् आनयामि। एकः जलपान त्वं केवल खादितवान्। हे मित्राणि, किं वार्ताः? भाग्यश्री स्वस्य इतिहासनिबन्धम् असफलं कर्तुं प्रवृत्ता अस्ति। पुनः आहो, सा करिष्यति, सदा करोति। क्षणे किन्तु कार्यं समाप्तं भवति। कार्यं करोति संस्कृति कार्याणि सम्पादयितुं सम्यक् कर्तुं च भेदः अस्ति। तथा च भाग्यश्री भवता एकस्य समयसीमायाः एड्रिनलिन् धावनस्य उपरि अवलम्बनं त्यक्तवान्। अहं जानामि, परन्तु अहं विचलित भवति। तस्य विषये कथयतु। मम संस्कृतस्य प्रश्नोत्तरी अस्ति। मम पाठ्यपुस्तकम् अपि न उद्घाटितम्। पश्यतु, अहम् एकः नास्मि। त्वं किमपि कार्यं करोषि। सर्वदिवस मम कोठरी व्यवस्थितवान् अस्मि। हे सर्वे, किं प्रचलति? विलम्बः केन्द्रीयः। युवा उत्तमे छात्रे समय व्यवस्थापनम् अवश्यम् अधीयताम्। कार्यविलम्बः केवलं कार्यस्य स्थगनं नास्ति, एषः अनावश्यक तनावं जनयति, कार्यगुणं च ह्रासयति। परन्तु अहं विचलित भवति। अहं सर्वाणि कार्याणि चिन्तयामि, तथा च अहं केवलं जमामि। सामान्यं भावः भाग्यश्री, किन्तु असाध्यं नास्ति। किं तं विचारः? कार्याणि लघूनि सुकराणि खण्डानि कृत्वा आरभ्यताम्। अनुमानं करोमि यत् न। अथवा पोमोडोरो तंत्र प्रयुज्यतां। 25 निमेषात् कार्यं कुर्यात्, ततः विरामः। एतेन एकाग्रता वर्धते। सा कदापि न शृणोति। एषा श्रुतिस्य उपदेशः न भवतु। प्रत्येकस्य उचितः उपायः अन्वेष्टव्यः। धनश्री तव कथम्? अहम् अभिभूत भवति। एतावत् कार्यम् अस्ति। सर्वाधिक प्रामुख्यात् कार्यम् अभस्व, तत् सम्पूर्णे फलं महान् भविष्यति। शेषं तत् कुर्याति। साहाय्यं याचयन्तु, लज्जां मा कुरु। अपि च भवतु एकम् अध्यायं पठितुं शक्नोमि। उत्तमम्, अहं साहाय्यं करिष्यामि। एषः प्रथमपादः। एवं ते आरभन्ते। सुकरं न भविष्यति, किन्तु यत्नेन साहाय्येन च ते समयव्यवस्थापनं शिक्ष्यन्ते, कार्यविलम्बं च जयिष्यन्ति। स्मर्यतां लघुतमाः अपि पादाः महान् परिवर्तनं Thank you. योजयितुं